श्रीगुरुभ्यो नमः। हरिः ओम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। ஓம். சத்குரு சதாசிவ பிரம்மேந்திராளின் ஆராதனையை முன்னிட்டு இன்னைக்கு அவருடைய யோக சுதாகரம் என்கிற யோக சூத்திரத்தின் வியாக்கியானத்தின் முதல் பாதம் சமாதி பாதத்தின் வியாக்கியானத்தை பாராயணம் பண்ணலாம்னு தோணித்து. ஸ்ரீ குருभ्यो நமः. ஹரிஹி ஓம். शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्. योगसुधाकरे प्रार्थनश्लोकाः. यद्भावनादवापीयं प्रत्यक्चितिरनामया क्लेशकर्माद्यन् असंस्पृष्टं तमीशं कञ्चना भजे. श्रीमत्पतञ्जलेस्तस्य पदद्वन्द्वमनिन्दितं वन्दे येन मनः कायवाचां शुद्धिरकार्यसौ. विद्यारत्नं मया लब्धं यत् कृपापारवारिधेः वन्दे तान् विबुधैर्वन्द्यान् वन्दाकानन्ददान् गुरून्. श्रीमद्देशिकवक्त्राब्जान् निशम्याथ विलोढ्यतां फणीन्द्रभणितेः काचिद् वृत्तिरारभ्यते मया. इह खलु भगवान् पतञ्जलिः प्रेक्षावत् प्रत्योपैकं शास्त्रप्रतिपाद्यं दर्शयति. ओम श्री गणेशाय नमः. ओम श्री सरस्वत्यै नमः. ओम श्री सद्गुरुभ्यो नमः. प्रणतिं कुर्मः श्री सदाशिवेन्द्राय. योगसुधाकरे समाधिपादः. प्रथमसूत्रः. अथ योगानुशासनम्. अत्र अथ शब्दः आरम्भार्थः. अर्थान् मङ्गलार्थश्च युजसमाधौ इति धातोर्योगः समाधिः. तस्य अनुशासनं हैरण्यगर्भशास्त्रम् अनुसृत्य शिष्यते व्याख्यायते. स साधनः स फलः समाधिरनेनेति अनुशासनं शास्त्रम्. तथा च कस्मैचित् कैवल्यकामाय प्रतिपाद्य योगप्रतिपादकं शास्त्रम् आरभ्यत इत्यर्थः. तत्र समाधिर्द्विविधः, सम्प्रज्ञातो सम्प्रज्ञातश्चेति. स च चित्तस्य धर्मः. चित्तं हि त्रिगुणात्मकत्वात् पञ्चभूम्युपेतम्. भूमयश्च क्षिप्तं मूढं विक्षिप्तम् एकाग्रं निरुद्धम् इति. तत्र रजसा विषयेषु क्षिप्यमाणं क्षिप्तं, तमसा निद्रालस्यादिवृत्तिमन्मूढम् ईषद्रजस्तमः संस्पृष्टेन सत्त्वेन कादाचित्कध्यानयुक्ततया क्षिप्ताद् विशिष्टं विक्षिप्तं विधूतरजस्तमोमलेन शुद्धसत्त्वेन एकाग्रम् एकतानं प्रशान्तसकलवृत्तिकं संस्कारशेषं निरुद्धम्. एवञ्च आद्यभूमित्रय परित्यागेनावशिष्ट भूमिद्वयोपेतस्य चित्तस्य समाधिद्वयं धर्म इति विवेकः. अधुना द्विविधस्य समाधेः साधारणं लक्षणं लक्षयति. योगः चित्तवृत्तिनिरोधः. रजस्तमोवृत्त्योर्निरोधो योग इत्यर्थः. अतः सात्विकवृत्तिसत्त्वेऽपि सम्प्रज्ञाते न अव्याप्तिः. ननु बुद्धिवृत्तिस्वभावायाः चितिशक्तेर्वृत्तिनिरोधे कथं स्थितिरित्याशङ्क्याः तदा द्रष्टुः स्वरूपे वस्थानम्. यदा सर्वासां वृत्तीनां निरोधः तदा द्रष्टुः चितिशक्तेः स्वाभाविके स्वरूपे स्थितिः कुसुमापगमे स्फटिकमणेरिव इत्यर्थः. चितिशक्तेश्चैतन्यमात्रं स्वभावो न वृत्तयः इति भावः. ननु तर्हि व्युत्थाने चितिशक्तेः स्वरूपात् प्रच्युतिः स्यात् इत्यत्राह वृत्तिसारूप्यमितरत्र. यद्यपि निर्विकारा चितिशक्तिः सदा स्वरूप एव अवतिष्ठते, तथापि निरोधात् अन्यत्र वृत्तिषु उत्पद्यमानासु तत्र चितिच्छायायां प्रतिबिम्बतायं तद् अविवेकात् तत् तादात्म्यमापन्नेव चितिशक्तिर्भवति जपारक्त इव स्फटिकः. अतो न स्वरूपात् प्रच्युतिः. न हि लौहित्यभ्रमसमये समस्तिस्फटिकमणेरवदातस्वभावात् प्रच्युतिरिति भावः. एतेन सूत्रद्वयेन अर्थात्
यद् निरोधे चितिशक्तिः स्वरूपप्रतिष्ठा यद् व्युत्थाने स्वरूप अप्रतिष्ठेव भवति तच्चित्तमिति द्वितीयसूत्रगतचित्तपदं व्याख्यातं भवति। अधुना निरोद्धव्यानां वृत्तीनां इयत्तामाः वृत्तयः पञ्चतय्यः क्लिष्टाः। पञ्चतय्यवर्था अवयवा वक्ष्यमाणाः प्रमाणादयः यासां सामान्यवृत्तीनां ताः पञ्चतय्यो वृत्तयश्चित्तस्य परिणामः। बहुवचनं तु मैत्रादिपुरुषवहत्वाभिप्रायेण। ताः कीदृश्यः? क्लिष्टाः अक्लिष्टाः वक्ष्यमाणैः क्लेशैः संश्लिष्टाः स्वरूप अप्रतिष्ठाप्रत्ययाः क्लिष्टाः तैरसंश्लिष्टाः स्वरूपप्रतिष्ठाप्रत्ययाः अक्लिष्टाः। यद्यपि पञ्चस्वेव क्लिष्टानाम् अक्लिष्टानां च अन्तर्भावः तथापि क्लिष्टा एव निरोद्धव्या इति मन्दबुद्धिं वारयितुं ताभिः सह क्लिष्टा अपि उदाहृताः। अथ नामधेयलक्षणाभ्यां वृत्तिर्विशदयितुं सूत्रषट्कमाः प्रमाणविपर्ययविकल्पनिद्रास्मृतयः। अतोपरा वृत्तिर्न समस्ति इत्युद्देशसूत्रस्य फलम्। प्रत्यक्ष अनुमान आगमाः प्रमाणानि त्रीण्येव प्रमाणानीति भावः। वृत्तौ अज्ञातार्थावगाही चितिशक्तेः प्रतिबिम्बः प्रमा तत्करणं वृत्तिः प्रमाणं तत्त्वं प्रमाणसामान्यलक्षणम्। अत्र चक्षुरादिद्वारा व्यक्तिविशेषनिर्धारणी चित्तवृत्तिः प्रत्यक्षप्रमाणम्। तदाकारवृत्तौ चितिशक्तेः प्रतिबिम्बः प्रत्यक्षप्रमा। एवं ध्यानसमाधिद्वारा चितिशक्तिविशेष अवद्योतिका संप्रज्ञाताख्या चित्तवृत्तिः प्रत्यक्षप्रमाणम्। ज्ञाता चितिशक्तिः फलम्। लिङ्गज्ञानद्वारा लिङ्गिसामान्यनिर्धारिणी वृत्तिरनुमानम्। तत्र प्रतिबिम्बोऽनुमितिः। पदार्थज्ञानद्वारा व्याख्यार्थावगाहिनी वृत्तिरागमः। तत्र प्रतिबिम्बः शब्दः। अनुमान आगमौ उभयत्र समानौ इति पृथङ् नोदाहृतौ। विपर्ययो मिथ्याज्ञानम् अतद्रूपप्रतिष्ठम्। विपर्ययः इति लक्ष्यनिर्देशः। मिथ्याज्ञानं बाधानन्तरं व्यवहार अजनकं यत् अतद्रूपप्रतिष्ठं तस्यार्थस्य यद् रूपं पारमार्थिकं स्वरूपं तत्र अप्रतिष्ठितं तद् अनवगाहि तत्त्वं लक्षणम्। अतो न विकल्पे अतिव्याप्तिः तस्य बाधितत्वेऽपि केषाञ्चित् पण्डितानां व्यवहारजनकत्वात् नापि संशये तस्यापि लक्ष्यत्वात्। शब्दज्ञानानुपाती वस्तुशून्यो विकल्पः। राहोः शिरः इति शब्दश्रवणानन्तरं जायमाना वस्तु शून्या वृत्तिर्विकल्पः। अतो वाक्यार्थगोचरवृत्तौ न अतिव्याप्तिः तस्या वस्तुशून्यत्व अभावात् नापि विपर्यये तस्य शब्द ज्ञान अनुपातित्वात्। अभावप्रत्यालम्बना वृत्तिर्निद्रा। वस्त्वभावः प्रतीयते यस्मिन्नावरके तमसि सति तत्तमोभावप्रत्ययः तं विषयीकुर्वती वृत्तिर्निद्रा। तस्याः सुखमहमस्वाप्सं न किञ्चिद् अवेदिशम् इति स्मरणस्य अनुभवपूर्वकत्वात् वृत्तित्वम्। अनुभूतविषयासम्प्रमोषः स्मृतिः। अनुभूतस्य पित्रादेः असम्प्रमोषः तद् अनुभवजन्यम् अनुसन्धानं स्मृतिरिति अर्थः। एतेन वृत्तय इत्यादि अनुभूतविषयत्यन्तेन सूत्रसप्तकेन द्वितीयसूत्रगतवृत्तिपदं व्याख्यातं भवति। इतोऽवशिष्टेन पादेन निरोधपदम् अर्थाद् व्याख्यायते इति द्रष्टव्यम्। अधुना पञ्चविधवृत्तिनिरोध उपायमाह अभ्यासवैराग्याभ्यां तन्निरोधः। चित्तस्य निसर्गतो निर्गत स्रगादिगोचरवृत्तिसरित्पूरं वैराग्येण विनिवार्य समाध्यभ्यासेन प्रशान्तप्रवाहः सम्पाद्यते। अतस्तद् उभयनिबन्धनो निरोध इत्यर्थः। ननु जपादौ आवृत्ति लक्षणोऽभ्यासो विधातुं पार्यते को नाम निरोधेऽभ्यास इत्यत आह। तत्र स्थितौ यत्नोऽभ्यासः तत्र तयोर्मध्ये स्थितिः नैश्चल्यं निरोधः तत्र चर्मणि द्वीपनं हन्ति इतिवत् निमित्तार्थेयं सप्तमी। एवं च
स्थितिनिमित्तको यत्नो मानस उत्साहः स्वत एव बहिः प्रवाहशीलं चित्तं सर्वथा निरोत्स्यामि इत्येवंविधम् उत्साह आवर्त्यमानोऽभ्यासः इत्युच्यते। ननु अद्यतन अभ्यासः स्वयम् अदृढः सन् अनादिसञ्चितव्युत्थानसंस्कारान् कथम् अभिभवेत् इत्याशङ्क्याः स तु दीर्घकालनैरन्तर्य सत्कारासेवितो दृढभूमिः। यदि दिवसैर्मासैर्वा समाधिसिद्धिं वाञ्छेत् तदा विद्यमानाः चत्वार एव वेदाः तान् अध्येतुं गतस्य माणवकस्य पञ्चदिवसाः अतीताः नाद्यापि असौ समागतः इति मूढवचन अनुसार्येवायं योगी स्यात्। अतः संवत्सरैर्जन्मभिर्वा दीर्घकालं योग आसेवितव्यः। तथा च स्मर्यते अनेकजन्म संसिद्धः ततोऽपि याति पराङ्गतिम् इति। यदि चिरमासे जानोऽपि विच्छिद्य विच्छिद्य आसेव्येत तर्हि उत्पद्यमाना योगसंस्काराः समानान्तरभाविविच्छेदकालीनैः व्युत्थानसंस्कारैरभिभूयेरन्। अतो निरन्तरमासेवितव्यः। सत्कारः आदरः। अनादरे लयविक्षेपकषायादयः प्रसज्येरन्। तस्मात् आदरेण आसेवितव्यः। दीर्घकालादित्रयविध्येन आसेवितस्य समाधे दृढभूमित्वं नाम प्रबलतर दुःखेनापि चालयितुम् अशक्यत्वम्। तच्च स्मर्यते यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते इति। अथ वैराग्यं द्विविधम् अपरं परं चेति। अपरं च गतमानव्यतिरेक एकेन्द्रियवशीकारभेदेन चतुर्विधम्। तत्र आद्यत्रयम् अर्थात् सूचयन् साक्षात् चतुर्थमाह दृष्ट आनुश्रविक विषयवितृष्णस्य वशीकारसंज्ञा वैराग्यम्। स्रक् चन्दनादयोः विषया दृष्टाः, वेदोक्तस्वर्गादयः आनुश्रविकाः। तत्र उभयत्रापि सत्यामपि तृष्णायां विवेकतारतम्येन यतमानादिवैराग्यत्रयं भवति। यतमानत्वं नाम अस्मिन् जगति किं सारं किम् असारम् इति गुरुशास्त्राभ्यां विज्ञास्यामि इति उद्योगः। स्वचित्ते पूर्वं विद्यमानानां दोषाणां मध्ये अभ्यस्यमानेन विवेकेन एतावन्तः पक्वा एतावन्तो अवशिष्टा इति विवेचनं व्यतिरेकः। दृष्टानुश्रविक विषयप्रवृत्तेः दुःखात्मकत्वबोधेन तां प्रवृत्तिं परित्यज्य मनस्यौत्सुक्यमात्रेण तृष्णास्थापनम् एकेन्द्रियत्वम्। वितृष्णत्वं वशीकारः। तद् इदमपरं वैराग्यम् अष्टाङ्गयोगप्रवर्तकत्वेन सम्प्रज्ञातस्य अन्तरङ्गम् असम्प्रज्ञातस्य तु बहिरङ्गम्। अथ तस्य अन्तरङ्गं परवैराग्यमाह तत्परं पुरुषख्यातेर्गुणवैतृष्ण्यम्। सम्प्रज्ञातसमाधि अभ्यासपाटवेन गुणत्रयात्मकात् प्रधानात् विविक्तस्य पुरुषस्य ख्यातिः साक्षात्कारः। तस्मात् अशेषगुणत्रयव्यवहारे वैतृष्ण्यं यत् तत्परं वैराग्यम् इत्यर्थः। इत्थम् अभ्यासवैराग्ये निरूप्य तत्साध्यं समाधिमाह। वितर्क विचार आनन्द अस्मितारूप अनुगमात् सम्प्रज्ञातः। सम्यक् प्रज्ञायते येन भाव्यं वस्तु स सम्प्रज्ञातः। समाधिः भावना विशेषः। स च वितर्कादिरूपैश्चतुर्भिः अनुगमात् चतुर्विधः। स वितर्कः, स विचारः, सानन्दः, सास्मिता इति। तत्र भावनया भाव्यभूतेन्द्रियगोचर साक्षात्कारः स वितर्कः। पञ्चतन्मात्रान्तः करणगोचरः साक्षात्कारः स विचारः। रजस्तमोलेश अनुविद्ध सत्त्वप्रधानबुद्धिगोचर साक्षात्कारः सानन्दः। शुद्ध सत्त्वप्रधान महत्तत्त्वगोचरः साक्षात्कारः सास्मितः। तत्र वितर्कविचारद्वयं ग्राह्यम्, आनन्दो ग्रहणम्, अस्मिताख्यो गृहीता। तेषु ग्राह्यगृहीतृषु भावनोत्कर्षः सम्प्रज्ञातो योग इत्यर्थः। इत्थम् अपरवैराग्यसाध्यं सम्प्रज्ञातं निरूप्य
परवैराग्यसाध्यम् असम्प्रज्ञातमाह विरामप्रत्ययाभासपूर्वः संस्कारशेषोऽन्यः। विरामो वृत्त्युपरमः तस्य प्रत्ययः कारणं वृत्ति उपरमार्थः प्रयत्नः तस्याभ्यासः पौनःपुन्येन सम्पादनं तत्पूर्वस्तज्जन्यः सम्प्रज्ञातात् अन्यः संस्कारशेषः प्रशान्तसकलवृत्तिकस्य चित्तस्वरूपस्य दुर्लक्षत्वात् संस्काररूपेण योपशिष्यते सः असम्प्रज्ञातः इत्यर्थः। सोऽयम् असम्प्रज्ञातो द्विविधः भवप्रत्ययः उपायप्रत्ययश्चेति। तत्राद्यो मोक्षमाणैः हेयः तमाह भवप्रत्ययो विदेहप्रकृतिलयानां भवन्ति अस्मिन् जन्तवः इति भवः संसारः अविद्याख्यः। सः प्रत्ययः हेतुर्यस्य स संसारमूलो असम्प्रज्ञातः। स च भूतेन्द्रियेषु आत्मत्वभावनया विधूतदेहानां विदेहानाम् अव्यक्तमहदहङ्कारपञ्चतन्मात्रेषु प्रकृतिषु आत्मत्वभावनया लीनानां प्रकृतिलयानां भवन्त्यन्तवत्फलः। तदीयं चित्तं विवेकख्याति अभावात् सुप्तचित्तवल्लीनम् अभ्युत्थाय संसारे पतति इति भावः। अथ मुमुक्षुभिः उपादेयम् उपायप्रत्ययम् आह। श्रद्धा वीर्य स्मृति समाधि प्रज्ञापूर्वक इतरेषाम् मम अयं योगः एव परपुरुषार्थ साधनमिति प्रत्ययः श्रद्धा। स च उत्कर्षश्रवणेन उपजायते उत्कर्षश्च स्मर्यते तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्मात् योगी भवार्जुन इति। तस्य त श्रद्धायाम् अवसितायां वीर्यम् उत्साहो भवति सर्वथा योगं सम्पादयिष्यामि इति। एतादृश उत्साहेन तदा तदानुष्ठेयानि योगाङ्गानि स्मर्यन्ते तया च स्मृत्या सम्यग् अनुष्ठित समाधेः अध्यात्मप्रसादे सति ऋतंभरा प्रज्ञा उदेति। तत्पूर्वकः तत्प्रज्ञापूर्वकः असम्प्रज्ञातसमाधिः इतरेषां विदेह प्रकृतिलयेभ्यो अर्वाचीनानां योगिनां सिद्ध्यति इत्यर्थः। इत्थं परवैराग्यसाध्यं समाधिं विधाय तस्य तारतम्येन समाधेः शैघ्र्यतारतम्यम् आह। तीव्रसंवेगानाम् आसन्नः संवेगो वैराग्यम् तद्भेदाद् योगिनस्त्रिविधा मृदु संवेगा मध्यसंवेगास्तीव्रसंवेगाश्चेति। तत्र तीव्रसंवेगानाम् आसन्नः समाधिलाभः अल्पेनैव कालेन समाधिः लभ्यते इत्यर्थः। तीव्रसंवेगेषु एव तारतम्यमाह मृदु मध्य अधिमात्रत्वात् ततोपि विशेषः। मृदुतीव्रो मध्यतीव्रो अधिमात्रतीव्रश्च तेष्वपि उत्तरोत्तरस्य त्वरया सिद्धिर्द्रष्टव्या। तदेवम् अधिमात्रतीव्रस्य दृढभूमावसंप्रज्ञात समाधौ लब्धे सति पुनर्व्युत्थातुम् अशक्तं सन्मनो नश्यति। ततः प्रत्यक्चितिः स्वे महिम्नि निर्विघ्नं निरन्तरम् अवतिष्ठते इत्यर्थः। अथ असन्नतमसमाधिलाभे उपायान्तरम् उपदर्शयति। ईश्वरप्रणिधानात् वा ईश्वरः वक्ष्यमाणलक्षणः तस्मिन् परमगुरौ प्रणिधानं भावना विशेषः। तस्माद् आसन्नतमः समाधिलाभः। ईश्वरो हि समाराधन आदिना साधनेन आराधितः इदम् अस्येष्टमस्तु इति संसाराङ्गारे तप्यमानं पुरुषम् अनुगृह्णाति इति भावः। ननु पुष्करपलाशवत् निर्लेपस्य पुरुषस्य तप्यभावः कथम् उपपद्यते येन परमेश्वर अनुग्राहकतया कक्षीक्रियत इति चेत् उच्यते तापकस्य रजसः सत्वमेव तप्यम् बुद्ध्यात्मना परिणते सत्त्वे तप्यमाने तदारोह वशेन तदभेद अवगाहि पुरुषोऽपि तप्यते इति उपचर्यते। तदुक्तं सत्वं तप्यं बुद्धिभावेन वृत्तं भावा ये वा राजसास्तापकास्ते तस्याभेदग्राहिणी तामसीया वृत्तिस्तस्यां तप्य इत्युक्त आत्मा इति।
इत्थं तप्यमानं पुरुषं परमेश्वरः स्वेच्छया निर्माणकायम् अधिष्ठाय लौकिक वैदिक संप्रदाय प्रद्योतक अनुगृह्णाति इति अनवद्यम्। कः पुनः ईश्वरः इत्यत्राह क्लेशकर्म विपाक आशयैः अपरामृष्टः पुरुषविशेषः ईश्वरः। क्लिश्नन्तीति क्लेशाः वक्ष्यमाणलक्षणा अविद्यादयः कर्ममिश्ररूपं वक्ष्यमाणं विपच्यते इति विपाकः फलं जात्यायुर्भोगादिः आशेरते इत्याशयाः संस्काराः तैः अपरामृष्टः असंश्लिष्टः संश्लिष्टस्तु संसारी जीवः मुक्तस्तु असंश्लिष्टोऽपि पूर्वकाले तत्संश्लेषात् बद्ध इव। अतः पुरुषविशेषो नित्यमुक्त ईश्वरः तस्य सार्वज्ञमैश्वर्यं च अनादिसिद्ध प्राकृतशुद्धसत्त्वात्मक चित्तसम्बन्धात् इति द्रष्टव्यम्। अथ तत्र प्रमाणमाह तत्र निरतिशयं सार्वज्ञबीजम् तत्र ईश्वरे निरतिशयं सर्वज्ञत्वस्य बीजं मूलम् एतदुक्तं भवति अस्मदादिज्ञानं निरतिशयेन ज्ञानेन अविनाभूतं सातिशयत्वात् यत् सातिशयं तत् समानजातीयेन निरतिशयेन युक्तं यथा विभुपरिमाणेन कुम्भपरिमाणम्। अतः परिशेषाद् अनुमानसिद्धनिरतिशय ज्ञानवान् ईश्वरः इति। ननु अयमेकः एव ईश्वरः किम् अन्येऽपि सन्ति न इत्याह। स पूर्वेषामपि गुरुः कालेन अनवच्छेदात्। ये सर्गादौ उत्पन्नाः पूर्वे ब्रह्मादयः ते मास ऋतु अयन हायनादिरूपेण कालेन परिच्छिद्यन्ते। तदुक्तं ये रम्या ये शुभाचाराः सुमेरुगुरवोऽपि ये कालेन विनिगीर्णास्ते गरुडेनेव पन्नगाः इति। अतस्तेषामपि भगवान् एक एव गुरुरीश्वरः कालेन अनवच्छेदात् यः कालकालः इति श्रुतेः अनेनेश्वरस्य महाप्रभावत्वम् उक्तं भवति। अथ तस्य नामधेयमाह तस्य वाचकः प्रणवः तस्य परमेश्वरस्य प्रणवः प्रकर्षेण नयते स्तूयते अनेन इति प्रणवः ओङ्कारः वाचकोऽभिधायकः इत्यर्थः। इत्थं नामधेयम् अभिधाय पूर्वम् ईश्वरप्रणिधानात् इत्युक्तं तत्प्रणिधानं सफलम् उपदर्शयति द्वाभ्याम् तज्जपस्तदर्थभावनम्। ततः प्रत्यक्चेतनाधिगमोऽपि अन्तरायाभावश्च एतदुक्तं भवति तस्य प्रणवस्य यो जपः तस्मिन् दीर्घकालनैरन्तर्य सत्कारैस्तदर्थासङ्गचिद्रूपेश्वरभावनापुरःसरं प्राधान्येन आसेविते सति पश्चात् स्वत एव वाग्व्यापाररूपे तस्मिन् प्रवीणे वाचकस्य न्यग्भावात् तदर्थासङ्गचिद्रूपगोचर वृत्तिसन्तानं रूपभावनायां दीर्घकालादिभिः दृढम् आसेवितायां ततस्तत्प्रसादेन चित्तं निरोधाभिमुखं प्रत्यासत्यभावेन ईश्वरं विश्रान्तिभूमितया लभमानं सत् तत्सादृश्यात् स्वस्वामिनम् असङ्गचिद्रूपमात्मानं स्मारयित्वा अविषयतया तमपि अलभमानं निरिन्धनाग्निवत् स्वयं संस्कार अवशेषं भवति। ततः प्रत्यक्चेतनाधिगमः प्रत्यक्ष असौ चेतना तस्याः प्राप्तिरधिगमः सर्वान्तरतया भासमाना चितिशक्तिः स्वे महिम्नि निरन्तरं निर्विघ्नम् अवतिष्ठते। अतः सर्वासां वृत्तीनां प्रविलयात् अन्तरायाभावश्च भवति। अयमेक ईश्वरः प्रणिधानस्य विशेषः इति। केऽन्तरायाः इति अपेक्षायाम् आह व्याधिस्त्यान संशय प्रमाद आलस्य अविरति भ्रान्ति दर्शनालब्ध भूमिकत्व अनवस्थितत्वानि चित्तविक्षेपाः ते अन्तरायाः ये चित्तं योगाद् विक्षिपन्ति भ्रंशयन्ति ते नवविक्षेपाः योगस्य अन्तरायाः विघ्नाः। तत्र दोषत्रयवैषम्यनिमित्तो ज्वरादिव्याधिः चित्तस्य अकर्मण्यत्वं स्त्यानं विरुद्धकोटिद्वयावगाहि ज्ञानं संशयः अहिंसा सत्यादिसाधनानाम् अभावनं प्रमादः कायवाक्चित्त गुरुत्वात् अप्रवृत्तिः आलस्यं विषय अभिलाषो अविरतिः
अतस्मिन् तद्बुद्धिः भ्रान्तिदर्शनम्। कुतश्चिन्निमित्तात् समाधिभूमेः अलाभः अलब्धभूमिकत्वम्। लब्धायामपि तस्यां चित्तस्य अप्रतिष्ठान अवस्थितत्वम् इत्यर्थः। दुःख दौर्मनस्य अङ्गमेजगत्व श्वासप्रश्वास अविक्षेपः सहभवः। यथोक्तव्याधिजं दुःखं तच्च आध्यात्मिकादिभेदात् त्रिविधम्। विषयाभिलाषविघातान् मनसि क्षोभो दौर्मनस्यम्। सर्वाङ्गचलनम् अङ्गमेजयत्वम् तच्च योगाङ्गासनविरोधि। अपानः श्वासः स च रेचकविरोधि। प्राणः प्रश्वासः स तु पूरकविरोधि। अथवा श्वासो बाह्यकुम्भकविरोधि, प्रश्वासः आन्तरकुम्भकविरोधि। अङ्गमेजयत्वं कुम्भकद्वयविरोधि इत्यर्थः। नोच्छ्वेसन्नेव निःश्वस्यान्नैव गात्राणि चालयेत् इति कुम्भके तन्निषेधश्रवणात्। अत एते दुःखादयः विक्षेपैः सह भवन्ति, विक्षिप्तचित्तस्य भवन्ति इत्यर्थः। इत्थम् अन्तरायान् उक्त्वा ते कस्मान्न अशनीया इति अपेक्षायां पूर्वोक्तम् ईश्वरप्रणिधानमेव अस्मिन् अंशे स्मारयति। तत् प्रतिषेधार्थम् एकत्वघनाभ्यासः। तेषां सोपद्रवाणां विक्षेपाणां विनाशार्थम् एकतत्त्वस्य ईश्वरस्य अभ्यासः कर्तव्यः। एतदुक्तं भवति एकतत्त्वगोचर मनोवृत्तिप्रवाह अनुकूलो यत्नोऽभ्यासः। स च दीर्घकालनैरन्तर्य सत्कारैः दृढम् आसेवितव्यः। आसेविते च तस्मिन् व्याध्यादयः वासनाक्षणेनैव विशार आरुतां यान्ति। तदुक्तं वासनासम्परित्यागे यदि यत्नं करोष्यलं तत्ते शिथिलतां यान्ति सर्वाधिव्याधयः क्षणात् इति। अधुना सम्प्रज्ञातभूमिः उपैकाग्रतोपायान् मैत्री इत्यादि यथाभिमत इत्यन्तेन सूत्रसप्तकेन आह। मैत्री करुणा मुदित उपेक्षाणां सुखदुःखपुण्यापुण्यविषयाणां भावनातश्चित्तप्रसादनम्। चित्तं हि रागद्वेषपुण्यपापैः कलुषीक्रियते। तत्र स्वप्नादौ स्वेन अनुभूयमानं सुखम् अनुशेते सर्वं सुखजातं मे भूयात् इति कश्चित् धीवृत्तिविशेषो रागः। स च सुखजातस्य सामग्रि अभावेन सम्पादयितुम् अशक्यत्वात् चित्तं कलुषीकरोति। यदा तु सुखिप्राणिषु मैत्रीं भावयेत् सर्वेऽप्येते सुखिनो मदीयाः इति तदा तत् सुखं स्वकीयमेव सम्पन्नमिति तत्र रागो निवर्तते। न केवलं रागः किन्तु परगुण असहनदोष आविष्करणरूप असूय ईर्ष्यादिकमपि निवर्तते। निवृत्ते च राग असूय ईर्ष्यादौ वर्षास्त्वतीतासु शरत्सरिदिव चित्तं प्रसीदति। तथा दुःखमनुशेते सर्वं दुःखं सर्वथा मे मा भूत् इति कश्चित् प्रत्ययो द्वेषः। स च वैर्यादिषु सत्सु निवारयितुम् अशक्यत्वात् सदा हृदयं दहति। यदा स्वस्येव परेषां प्रतिकूलं दुःखं मा भूत् इत्यनेन प्रकारेण करुणां दुःखिप्राणिषु भावयेत् तदा वैर्यादिषु द्वेषो निवर्तेत। न केवलं द्वेषः किन्तु दुःखित्वप्रतियोगिक स्वसुखित्वप्रयुक्तो दर्पोऽपि निवर्तते। स च दर्पो भगवता दर्शितः ईश्वरोऽहम् अहं भोगी सिद्धोऽहं बलवान् सुखी आढ्योऽपि जनवानस्मि को अन्योऽस्ति सदृशो मया इति। अत उभयनिवृत्तौ चित्तं प्रसीदति। तथा प्राणिनः स्वभावत एव पुण्यं नानुतिष्ठन्ति पापं तु अनुतिष्ठन्ति। अतस्ते पुण्यपापे पश्चात् तापं जनयतः। यदि पुण्यपुरुषेषु मुदितां भावयेत् तदा तद्वासनया स्वयमपि अप्रमत्तः पुण्ये प्रवर्तते। तथा पापिषु उपेक्षां भावयन् स्वयमपि पापान् निवर्तते। अतः पश्चात्तापाभावेन चित्तं प्रसीदति। ननु पुण्यात्मसु मुदितां भावयतः पुण्ये प्रवृत्तिः फलवत्वेन उक्ता। सा च योगिनो न युक्ता तस्य पुनर्जन्मकरत्वात्। मैवं काम्यस्य इष्टापूर्तादेः जन्महेतुत्वादिह तु योगाभ्यासजन्यस्य जन्मापादकस्य अशुक्लकृष्णस्य पुण्यस्य विवक्षितत्वात्।
वक्षति च भगवान् सूत्रकारः कर्माशुक्लकृष्णं योगिनस्त्रिविधम् इतरेषाम् इति। अतो मैत्रादिभावनया रागादि वासनानिवृत्तौ प्रसादं स्थैर्यमापन्नं सच्चित्तम् एकाग्रतापदं लभते इत्यर्थः। तदुक्तं पौरुषेण प्रयत्नेन बलात् संत्यज्य वासनां स्थितिं बध्नासि चेत् तर्हि पदमासादयसि अलम् इति। ओम प्रच्छर्दन विधारणाभ्यां वा प्राणस्य प्राणस्य शरीरान्तर्गतस्य वायोः प्रच्छर्दनं द्वात्रिंशन्मात्राप्रमाणेन शनैः शनैः पिङ्गलया बहिर्विरेचनम्। रेचितं पश्चात् इडया षोडशमात्राप्रमाणेन अन्तरापूर्य पूरितस्य पुनश्चतुष्षष्टिमात्राप्रमाणेन विधारणम् अन्तरकुम्भकः। रेचितस्य वा उक्तप्रमाणेन बहिरेव विधारणं बाह्यकुम्भकः। अनेन रेचकपूरकबाह्याभ्यन्तरकुम्भकरूपप्राणायामत्रयं भवति। तेन प्राणस्पन्दे निरुद्धे सति चित्तदोषाः प्रदह्यन्ते। तथा च श्रुतिः यथा पर्वतधातूनां दह्यन्ते धमतामलाः तथेन्द्रियकृतादोषा दह्यन्ते प्राणनिग्रहात् इति। तत्र उपपत्तिर्वसिष्ठेन दर्शिता यः प्राणपवनस्पन्दः चित्तस्पन्दः स एव हि प्राणस्पन्दक्षये यत्नः कर्तव्यो धीमतोच्चकैः इति। अतः प्राणमनस्पन्दयोः सहभावित्वात् प्राणनिग्रहे मनो निगृह्यते। ननु सहस्पन्दो न युक्तः सुषुप्तौ चेष्टमानोऽपि प्राणे मनसो चेष्टमानत्वात् मैवन् विलीनत्वेन तदानीं मनस एव अभावात्। ननु क्षीणे प्राणे नासिकयोच्छ्वासीत् इति श्रुतिव्याहतम् इति चेत् न अनुल्बणत्वस्य क्षयत्वेन अत्र विवक्षितत्वात्। यथा पर्वतमारोहतः श्वासवेगो यावान् भवति न तावान् आसीनस्य विद्यते तथा प्राणायाम पाटवोपेतस्य एतस्माद् अल्पः श्वासो भवति। एतदेव अभिप्रेतः श्रूयते भूत्वा तत्रागतः प्राणः शनैरेव समुत्सृजेत् इति। अतः प्राणायामपाटवेन प्राणेनुरुद्धे सति निर्भृष्टनिखिलदोषं सच्चित्तम् एकाग्रतापदं लभते इत्यर्थः। विषयवती वा प्रवृत्तिः उत्पन्ना मनसः स्थितिनिबन्धनी नासाग्र जिह्वाग्र तालु जिह्वामध्य जिह्वामूलेषु प्रदेशेषु चित्तस्य संयमाद् दिव्यगन्धरसरूपस्पर्शशब्दविषयवत्यः संविदः प्रवृत्तयः शीघ्रमुत्पन्नाः सत्यो विश्वासमुत्पाद्य अतिसूक्ष्मेश्वरादौ मनसः स्थितिं बध्नन्ति। अतो मन एकाग्रतां प्राप्नोति इत्यर्थः। विशोका वा ज्योतिष्मति अष्टदलहृदम्बुजं रेचकेन ऊर्ध्वमुखं नीत्वा तत्कर्णिकस्थायां सुषुम्नाख्यायां नाड्यां सौरचान्द्रमसवैद्युतादिप्रभानिभस्य चित्ततत्त्वस्य ध्यानात् तज्ज्योतिर्गोचरा संविज्ज्योतिष्मती विशोका शोकशून्या प्रवृत्तिः उत्पन्ना सती मनसः स्थितिं सम्पादयति। ततस्तन्मन एकाग्रतां लभते इत्यर्थः। वीतरागविषयं वा चित्तम् शुकादीनां यद् वीतरागं चित्तं तस्य ध्यानात् योगिनः चित्तं नीरागं सत् एकाग्रं लभते इत्यर्थः। स्वप्ननिद्राज्ञानालम्बनं वा स्वप्ने शास्त्रीयं यन्मनोहरं वस्तु दृष्टं सुषुप्तौ यत् सुखं जायते तत्र ध्यानात् तद्ज्ञेयालम्बनं चित्तं निश्चलं सदैकाग्रतां लभते इत्यर्थः। यथाभिमतध्यानात् वा किं बहुना यथेष्टं यद्यत् शास्त्रार्थं दैवं रूपं तद्ध्यानात् चित्तम् अचञ्चलं सदैकाग्रतां लभते इत्यर्थः। ननु एतैः उपायैः एकाग्रतालाभे किं ज्ञापकम् इत्यत्राह परमाणुपरममहत्त्वान्तोऽस्य वशीकारः। अस्य एकाग्रताम् आपन्नस्य चित्तस्य सूक्ष्मे स्थूले वा वस्तुनि निमिषमानस्य परमाण्वन्तः परममहत्त्वान्तः वशीकारो अप्रतिघातो भवति इत्यर्थः। इत्थम् एकाग्रतोपायान् सावान्तरफलान् उक्त्वा तत्समुत्पन्नैकाग्रता अभिवृद्धिलक्षणस्य सबीजसमाधेः सविषयं स्वरूपमाह
क्षीणवृत्तेरभिजातस्य इव मणेर्ग्रहितृग्रहणग्राह्येषु तत्स्थतञ्जनता समापत्तिः। अभिजातस्य अत्यवदातस्य स्फटिकमणेर्यथा जपाकुसुम उपारागात् स्वरूप अभिभवेन रक्ताकारता भवति, एवं क्षीणवृत्तेर्विधूतरजस्तमोवृत्तिकस्य चित्तस्य भूतेन्द्रियतन्मात्रान्तःकरण रजस्तमो लेशानुविद्दाहङ्कार विधूतरजस्तमोमलशुद्ध सत्त्वात्मक महत्तत्त्वेषु ग्राह्यग्रहणगृहीतृषु तत्स्थस्य तदुपरक्तस्य तदञ्जनता स्वरूपपरित्यागेन तद्रूपता तस्य सम्यगापत्तिः संप्रज्ञातसमापत्तिरित्यर्थः। इत्थं सामान्यतः संप्रज्ञातसमापत्तिमुक्त्वा अधुना वितर्कविचाररूप ग्राह्यसमापत्तेः सवितर्क निर्वितर्क सविचार निर्विचारभेदेन चातुर्विध्यम् आह। तत्र शब्दार्थज्ञानविकल्पैः संकीर्णा सवितर्का। गौः इति शब्दः गौरित्यर्थः गौरिति ज्ञानं। तेषां परस्परतादात्म्यगोचरा ये विकल्पाः तैः संकीर्णा। तत्तुल्या सवितर्का समापत्तिः तस्या विकल्पत्व अविशेषात् इत्यर्थः। स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्रा निर्भासा निर्वितर्का। शब्दज्ञानाभ्यं विकल्पित एवार्थे शब्दसंकेतो गृह्यते तस्य स्मृत्या शाब्दबोधो विकल्प एव जायते। अतः संकेतस्मृतेः परिशुद्धौ प्रलये सति तत्कार्यस्य विकल्पस्य प्रलयात् समाधिभावना स्वीयभवनात्व शून्येव भूत्वा अविकल्पितार्थमात्रेणेव निर्भास्यमाना निर्वितर्का समापत्तिरित्यर्थः। उक्तन्यायमन्यत्र अतिदिशति। यतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता। एतयैव विकल्पित स्थूलाकारया च वितर्कया अविकल्पित स्थूलाकारया निर्वितर्कया च सूक्ष्मविषया स्वशब्दज्ञानाभ्यम् अभेदेन विकल्पित सूक्ष्मतन्मात्रेन्द्रियगोचरा सविचारा अविकल्पित सूक्ष्मतन्मात्रेन्द्रियगोचरा निर्विचारा च व्याख्याता भवति इत्यर्थः। किं निर्विचार समापत्तेस्तन्मात्रेषु एव अवसानं न इत्याह। सूक्ष्मविषयत्वं च अलिङ्गपर्यवसानम्। अस्याः समापत्तेः सूक्ष्मविषयत्वम् अलिङ्गे प्रधाने पर्यवस्यति। तथा हि तन्मात्रेभ्यो हङ्कारः सूक्ष्मः तस्मादपि महान् ततोऽपि प्रधानं तद्धि न लीयते इति अलिङ्गमुच्यते। ततः परं न सूक्ष्मा प्रकृतिः समस्ति। पुरुषस्तु न प्रकृतिः सर्गे निमित्तमात्रमिति ध्येयम्। सम्प्रज्ञातसमापत्तिरुपसंहरति ता एव सबीजः समाधिः। ता एव पूर्वोक्ता एव विवेकख्याति अभावेन बन्धबीजसत्वात् स बीजः समाधिरित्यर्थः। इत्थं सम्प्रज्ञातम् उपसंहृत्य असम्प्रज्ञातम् उपायप्रत्ययम् उपसंहर्तुं तस्य पूर्वरङ्गं निर्विचार अतिशयमाह। निर्विचार वैशारद्ये अध्यात्मप्रसादः। निर्विचारस्य प्रधानपर्यन्त सूक्ष्मगोचरस्य यद्वैशारद्यम् अभ्यासपाटवेन तस्य प्रधानान्तन्यग्भावात् चितिशक्तेः उद्वेगः तस्मिन् सति अध्यात्मनश्चितिशक्तेः प्रसादः ख्यातिर्जायते। ततः किं ऋतंभरा तत्र प्रज्ञा। तत्र पुरुषख्यातौ सत्यां ऋतं सत्यमात्मानं बिभर्ति प्रकाशयति इति ऋतंभरा प्रज्ञा धर्ममेघः समाधिर्जायते इत्यर्थः। ऋतंभरत्वोपपत्तिमाह। श्रुत अनुमानप्रज्ञाभ्याम् अन्यविषया विशेषार्थत्वात् सूक्ष्मव्यवहित विप्रकृष्टवस्तुषु योगिप्रत्यक्षं निवर्तते। आगम अनुमानाभ्यां तानि वस्तूनि ज्ञायन्ते। ते च श्रुत अनुमानजन्ये प्रज्ञे सामान्यमेव गोचरयतः। इदं तु योगिप्रत्यक्षं विशेषगोचरत्वात् ऋतंभरम् इत्यर्थः। तस्याः प्रज्ञायाः असंप्रज्ञातसमाधौ बहिरङ्गत्वसिद्ध्यर्थम् उपकारित्वमाह। तज्जः संस्कारो अन्यसंस्कारप्रतिबन्धी। तस्याः प्रज्ञायाः अभ्यासजन्यो यः संस्कारः
स च अन्यान् व्युत्थान संस्कारान् प्रतिबध्नाति बाधते इति तत् प्रतिबन्धी इत्यर्थः। इत्थम् असम्प्रज्ञातसमाधेर्बहिरङ्ग साधनम् अभिधाय निरोधप्रयत्नस्य अन्तरङ्गसाधनतां सूचयन् निर्बीजम् उपसंहरति। तस्यापि निरोधे सर्वनिरोधात् निर्बीजः समाधिः। परवैराग्यसहकृत विरामप्रत्ययेन प्रज्ञासंस्कारस्यापि निरोधे सति उत्पत्स्यमानप्रज्ञासंस्कारस्य सर्वस्यापि निरोधात् अशेषबन्धनिवृत्तेः निर्बीजः समाधिर्लभ्यते। तस्मिन् समाधौ लब्धे सति पुनर्व्युत्थातुम् अशक्तं सत् चित्तं नश्यति। ततः कूटस्थनित्यानन्ता शुद्धा चितिशक्तिः स्वे महिम्नि निरन्तरं निर्विघ्नम् अवतिष्ठते इति अतिशोभनम्। श्रीगुरुभ्यो नमः। हरिः ओम्। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्।